श्रीहनुमद्रक्षास्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्रक्षास्तोत्रं सम्पूर्णम्। आपदुद्धारक श्रीहनुमत्स्तोत्रम्। श्रीहनुमते नमः। अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं। हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा।
आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम् अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च शटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेका लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमसो महान् महादष्ट्रो महासूरः सद्गतिः सत्त्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री हनुमद रक्षास्तोत्रम् प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्
मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्रक्षा स्तोत्रं सम्पूर्णम्। आपदुद्धारक श्रीहनुमत्स्तोत्रम्। श्रीहनुमते नमः। अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं। हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः
सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेका लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महासूरः सद्गतिः सत्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडोर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं संपूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्
स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्रक्षा स्तोत्रं सम्पूर्णम्। आपदुद्धारक श्री हनुमत् स्तोत्रम्। श्री हनुमते नमः। अस्य श्री हनुमत् स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामिततेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्री हनुमत् स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनाम स्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान्
सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेकालङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महाशूरः सद्गतिः सत्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडोर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं संपूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्रक्षा स्तोत्रं संपूर्णम्। आपदुद्धारक श्री हनुमत् स्तोत्रम्। श्री हनुमते नमः। अस्य श्री हनुमत् स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं
नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्तश्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामिततेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैरृतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः
सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेकालङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महासूरः सद्गतिः सत्त्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्रक्षा स्तोत्रं सम्पूर्णम्। आपदुद्धारक श्री हनुमत् स्तोत्रम्। श्री हनुमते नमः। अस्य श्री हनुमत् स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्।
आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामिततेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षोमात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च शटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेकलङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महासूरः सद्गतिः सत्वरायणः
सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं संपूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद् रक्षा स्तोत्रं संपूर्णम्। आपदुद्धारक श्री हनुमत् स्तोत्रम्। श्री हनुमते नमः। अस्य श्री हनुमत् स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले
गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम् अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च शटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेका लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महाशूरः सद्गतिः सत्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडोर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः
विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं संपूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्रक्षाय स्तोत्रं संपूर्णम्। आपदुद्धारक श्री हनुमत् स्तोत्रम्। श्री हनुमते नमः। अस्य श्री हनुमत् स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामिततेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः।
दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च शटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेका लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णुरोमसो महान् महादष्ट्रो महाशूरः सद्गतिः सत्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडोर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा
रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत्। स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्रक्षास्तोत्रं सम्पूर्णम्। आपदुद्धारक श्रीहनुमत्स्तोत्रम्। श्रीहनुमते नमः। अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं। नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं। हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं। बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय। मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु। मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते। अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः। तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने। महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामिततेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः। राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्।
हनुमदष्टोत्तरशतनामस्तोत्रम् अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैरृतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च शटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेकालङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महाशूरः सद्गतिः सत्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः
रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्रीहनुमद्रक्षा स्तोत्रं सम्पूर्णम्। आपदुद्धारक श्रीहनुमत्स्तोत्रम्। श्रीहनुमते नमः। अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः
उदधिक्रमणः सीता शोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधू कण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतनु ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेकालङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महासूरः सद्गतिः सत्त्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं संपूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्री गणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्।
श्रीहनुमद्रक्षास्तोत्रं सम्पूर्णम्। आपदुद्धारक श्रीहनुमत्स्तोत्रम्। श्रीहनुमते नमः। अस्य श्रीहनुमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः। हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः। ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंसुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिका गर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनां
अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च सटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेकालङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महासूरः सद्गतिः सत्त्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडोर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रं संपूर्णम्। श्री हनुमद रक्षाय स्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कंठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित् ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। श्री हनुमद्रक्षाय स्तोत्रं सम्पूर्णम्। आपदुद्धारक श्री हनुमत् स्तोत्रम्। श्री हनुमते नमः। अस्य श्री हनुमत् स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान् देवता मम शत्रुमुखस्तम्भनार्थे सर्वकार्यसिद्ध्यर्थे च जपे विनियोगः ध्यानं चन्द्राभं चरणारविन्दयुगलं कौपीनमौञ्जीधरं नाभ्यां वैकटिसूत्रयुक्तवसनं यज्ञोपवीतावृतं
हस्ताभ्यामवलम्ब्य चाञ्जलिमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। मन्त्रः ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा अष्टवारं जपेत्। आपन्नाखिललोकार्तिहारिणे श्रीहनुमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्तश्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्तागतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे विलद्वारे प्रवेशे भूतशङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धियशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविप्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्निरुद्रायामिततेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्पदलनाय महात्मने ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपेत् ध्रुवम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। आपदुद्धारक श्रीहनुमत्स्तोत्रं सम्पूर्णम्। हनुमदष्टोत्तरशतनामस्तोत्रम्। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्रपाणिं चेतसि धीमहि। ॐ पारिजातप्रियो योगी हनुमान् हरिप्रियः प्लवगेन्द्रः पिङ्गलाक्षः शीघ्रगामी दृढव्रतः शङ्खचक्रवराभीतिपाणिरानन्ददायकः स्थायी विक्रमसम्पन्नो रामदूतो महायशाः सौमित्रिजीवनकरो लङ्काविक्षोभकारकः उदधिक्रमणः सीताशोकहेतुहरो हरिः बलिराक्षससंहर्ता दशकण्ठमदापहः बुद्धिमान्नैर्ऋतवधूकण्ठसूत्रविदारकः सुग्रीवसचिवो भीमो भीमसेनसहोदरः सावित्रविद्यांससेवी चरितार्थो महोदयः वासवाभीष्टदो भव्यो हेमशैलनिवासवान् किंशुकाभोग्रयतनुर्ऋजुरोमा महामतिः महाक्रमो वनचरः स्थिरबुद्धिरभिसुमान् सिंहिकागर्भनिर्भेत्ता भेत्ता लङ्कानिवासिनाम् अक्षशत्रुविनिघ्नश्च रक्षो मात्यभयावहः वीरः मृदुहस्तश्च पद्मपाणिर्जटाधरः सर्वप्रियः सर्वकामप्रदः प्रांशुमुखः शुचिः विशुद्धात्मा विज्वरश्च शटावान् पाटलाधरः भरतप्रेमजनकश्चिरवासा महोक्षधृक् महास्त्रबन्धनसहो ब्रह्मचारी यतीश्वरः महौषधोपहर्ता च वृषपर्वा वृषोदरः सूर्योपलालितः स्वामी पारिजातावतंसकः सर्वप्राणधरोऽनन्तः सर्वभूतादिगो मनुः
रौद्राकृतिर्भीमकर्मा भीमाक्षो भीमदर्शनः सुदर्शनकरो व्यक्तो व्यक्तास्यो दुन्दुभिस्वनः सुवेलचारी मैनाका हर्षदो हर्षणप्रियः सुलभः सुब्रतो योगी योगिसेव्यो भयापहः बालाग्निमथितानेका लङ्कावासिगृहोच्चयः वर्धनो वर्धमानश्च रोचिष्णु रोमसो महान् महादष्ट्रो महाशूरः सद्गतिः सत्त्वरायणः सौम्यदर्शी सौम्यवेशो हेमयज्ञोपवीतिमान् मौञ्जी कृष्णाजिनधरो मन्त्रज्ञो मन्त्रसारथिः जितारातिः षडूर्मिश्च सर्वप्रियहिते रतः एतैर्नामपदैर्दिव्यैर्यः स्तौति तव सन्निधौ हनुमस्तस्य किं नाम नो भवेद्भक्तिशालिनः प्रणवञ्च पुरस्कृत्य चतुर्थ्यन्तैर्नमोऽन्तकैः एतैर्नामभिरव्यग्रैरुच्यते हनुमान् भवान् ऋणरोगादिदारिद्र्यपापक्षुदपमृत्यवः विनश्यन्ति हनुमस्ते नाम संकीर्तनक्षणे भगवन् हनुमन्नित्यं राजवश्यं तथैव च लक्ष्मीवश्यं च श्रीवश्यमारोग्यं दीर्घमायुषम् प्राधान्यं सकलानां च ज्ञातिप्राधान्यमेव च वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते वीर्यं तेजश्च भक्तानां प्रयच्छसि महामते। श्री हनुमद अष्टोत्तरशतनाम स्तोत्रम संपूर्णम। प्रिय दर्शकों, इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं अगले वीडियो में। जय श्री राम।